सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अथोऽध्यायागस्य पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वोदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जक्रामतु शासनानशने अभि तस्माद्विराजजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो असंशूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्योदजायत श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीचरणलाक्षाङ्गसाक्षात् श्रीवत्सवक्षसे क्षेमङ्गराय सर्वेषाम् श्रीरङ्गेशाय मङ्गलम् अस्तु श्रीस्तनकस्तूरीवासनाद्वासितो रसेत् श्रीहस्तगिरिनाथाय देवराजाय मङ्गलम् कमलाकुजकस्तूरी कर्दमाङ्गतवक्षसेत् यादवाद्रिनिवासाय सम्पत्पुत्राय मङ्गलम् नीलाचलनिवासाय नित्याय परमात्मने सुभद्रा प्राणनाथाय श्रीजगन्नाथाय मङ्गलम् स्वोच्चिष्टमालिकाम् बन्धगन्धबन्धुरजिष्णवेत् विष्णुजुत्तुतनोजायै गोदायै नित्यमङ्गलम् श्रीनगर्याम् महावर्याम् तामरवर्णि उत्तरीतरेत् श्रीरिन्द्रणे मूलधाम्ने षडगोपाय मङ्गलम् मङ्गलाशासनपदैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैस्कृतायास्तु मङ्गलम् ఏడుకొండల యత్పురుషేణ హవిషా దేవాయజ్ఞమతన్వతా వసంతో అస్యాపీదాస్యం శ్రీకైధ్వస్య రథమిః తత్తాస్యాసన్ వైభయః